श्रीराघवेन्द्र अष्टकम् तटवसते, वरमन्त्रालयमूर्ते कुरु करुणां मयि भीते तव पादार्चनसक्ते तव नामामृतमते दिश दिव्यां दृशमूर्ते तव सन्तत भक्ते कृतगीता सुविवृत्ते कविजनसंस्कृतवृत्ते कुरु वसतीं मम चित्ते परिवृतभक्तार्ते योगीन्द्रार्चित पादे योगिजनार्पितमोदे तिम्मण्णान्वय चन्द्रे रमतां मम हृदयम् तप्तसु काञ्चन सदृशे हस्ते, जपमाला वरभूषे रमतां मम हृदयम् श्रीरामार्पितचित्ते काषायाम्बरयुक्ते श्रीतुलसीमणिमाले रमतां मम हृदयम् मध्वमुनीडिततत्त्वं व्याख्यान्तं परिवारे ईडेहं सततं मे सङ्कटपरिहारम् वरविद्वन् मणिमान्यं वरदाने कल्पतरं वन्दे गुरुराजम् सुषमिन्द्रार्य कुमारैर्विद्येन्द्रैर्गुरुभक्त्या रचिता श्रीगुरुगाथा सज्जना मोदकरी इति श्री सुविद्येन्द्रतीर्थ विरचित श्रीराघवेन्द्र अष्टकम्